एव कल्पिनानि भूतानि जायन्ते अन्नेन जातानि जीवन्ति अन्नं प्रयन्ति साधुमुखी सन्ति कस्मिन् न्यासः पुनमेव वरुणं सुतरसुतरा हरिः भगवो ब्रह्मेति अकुन्तवाच तवसा ब्रह्म विशेषेक्षः तपो ब्रह्मेति सतपो संकल्पवस्तु प्रत्याशति तद्वत् तद्वास्यायाकयाज विद्या ब्रह्मन्नं प्राप्तान् आराध्यान्न अन्नमित्याच्येते एतद्वै मुक्तोऽन्नं रद्धयेत् मुक्तोऽन्नम् अन्नकुं राजते एतद्वै मध्यतोऽन्न रागुं राध्या मध्यतोऽस्मा अन्नकुं राजते एतद्वा अन्नतोऽन्नकुं राजतम् अन्नतोऽस्मा अन्नकुं राजते य एवं वेद क्षेम इति वाचि योगक्षेम इति प्राणापानयोः कर्मेति हस्तयोः गतिरिति पादयोः विमुक्तिरिति पायोः इति मानुषी सुजाता अनैवीः दुक्तिरिति उष्णा कालनिति विद्युति यश इति मनुष्यो ज्योतिरिषदग्नेषु प्रजापतिर्मुक्तमानन्द इत्युपस्थे सर्वमित्याकाशे तत्प्रतिप्रत्येति उपासीतु ఆయన కొద్దిగా అటు ఉంటే బాగుంటుంది పంతులు గారు సోమయాజులు గారికి చెప్పి ఆయన అడ్డుగా నుంచి చేస్తున్నారు కనపడకుండా వీళ్ళకి ఇబ్బంది అవుతుంది బయటకు వచ్చేస్తారు तद्ब्रह्मेत्युपासीत ब्रह्मवाचनान् भवति तद्ब्रह्म परिवृति इत्युपासीति पर्येणं वेत्ते दुषन्तस्तप्ताः पर्ये प्रियाः भ्रातृव्याः स यच्छायुष्ये यस्यासा वेच्छेति स एक स विद्युति अस्मान् लोकान् प्रत्येकते एतमन्नमयमात्मानं सङ्क्रमं पुण्य एतं प्राणमयमात्मानं उपसङ्क्रम्य एतं मनोमयमात्मानं उपसङ्क्रम्य एतं विज्ञानमुपसङ्क्रम्य इमान् लोकान् कामान् कामरूपस्य सञ्चरति एतस्तास्ते गायन्नास्ते अहमन्नम् अहमन्नादो अहमन्नादो अहमन्नाद श्लोककृतो अहमस्मि प्रौढार्तास्य पूर्णं देवेभ्यो अमृतस्य नाभायि विभो ददाति